तन्मे सर्वमाख्यात वैदेहीं प्रति वानराः। रामस्य चरितं श्रुत्वा हरयो रामसन्निधौ चोदयन्ति हनुमन्तं सीतावृत्तान्तकोविदं। श्रुत्वा ते वचनं तेषां हनुमान् मारुतात्मजा प्रणम्य शिरसा देवी सीतायै तां दिशं प्रति। प्रणम्य शिरसा देवी सीतायै तां दिशं प्रति उवाच वाक्यं वाक्यज्ञः सीताया दर्शनं यदा समुद्रं लङ्घयित्वा शतयोजनमायतम् आगच्छं जानकीं सीतां मार्गमाणो दिदृक्षया। तत्र लङ्केति नगरी रावणस्य दुरात्मना दक्षिणस्य समुद्रस्य तीरे वसति दक्षिणे। तत्र सीता मया दृष्टा रावणान्तपुरे सति सन्न्यस्य त्वयि जीवन्ति रामा राम मनोरथं। दृष्टा मे राक्षसी मध्ये तर्च्यमाना मुहुर्मुहुः राक्षसीभिः विरूपाभिः रक्षिता प्रमदावने दुःखमापद्य देवी तव दुःखोचिता सति। रावणान्तपुरे रुद्धा राक्षसीभिः सुरक्षिता एकवेणिधराधीना त्वयि चिन्ता परायणा। अधशय्या विवर्णाङ्गी पद्मिनी हिमागमे रावणात् निवृत्ता मत्तव्यकथनश्चया देवी। कथं?